वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य वैयाकरणसिद्धान्तलघुमञ्जूषायां सुबर्धविचारे प्रातिपदिकार्धलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रं पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति सप्तसु विभक्तिषु प्रथमा विभक्तिः आदौ वर्तते, तद्विधायकं सूत्रं प्रातिपदिकार्धलिङ्गपरिमाणवचनमात्रे प्रथमा इति। तस्य सूत्रस्य व्याख्यानं प्रथमः अंशः। द्वितीयः अंशः कोऽयं प्रातिपदिकार्थः। भाष्ये अयं प्रातिपदिकार्थः इति नैव निर्णीतः, तस्य प्रयोजनमुक्तं, परन्तु अयं प्रातिपदिकार्थः इति नैव निर्णीतः। अतएव बहवः मतभेदाः प्रातिपदिकार्थनिरूपणे समागताः। तृतीयः अंशः प्रातिपदिकार्थसूत्रस्य स्थाने तिङ् समानाधिकरणे प्रथमा इति न्यासः कृतः कात्यायनेन। अयं वाक्यसंस्कारपक्षे एव संगच्छते। अन्यः अंशः प्रवृत्तिनिमित्तं तदाश्रयः इति प्रातिपदिकार्थः शेखरकृता प्रतिपादितः, परन्तु प्राचीनाः किम् अभिप्रयन्ति इति प्राचीनाभिमतः प्रातिपदिकार्थः पाठ्यांशे विव्रियते। अन्तिमः अंशः भट्टोजीदीक्षितेन प्रतिपादितं वर्तते। प्रातिपदिकार्थसूत्रस्य स्थाने अर्धे लिङ्गे च प्रथमा तावन्मात्रमेव भवतु, अन्यत् सर्वम् अनेनैव गतार्थं भवति इति कञ्चित् मतम् उपस्थापयामास। तस्य विवरणं पाठ्यांशे प्रचलति। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति प्रथमाविभक्तिविधायकं सूत्रम्। तत्र स्वादिप्रत्ययाः विहिताः। केषु अर्थेषु एते प्रत्ययाः प्रवर्तन्ते इति संशयः भवति। अष्टाध्याय्यां प्रथमाध्याये चतुर्थपादे कारके इत्यारभ्य कारकसंज्ञाः उपात्ताः। ततः द्वितीयाध्याये तृतीयपादे विभक्तिविधायकानि सूत्राणि उक्तानि। तेषाम् अत्र ग्रन्थे सुबर्धविचारे तेषां कारक विभक्तिविधायकानां सूत्राणां विवेचनं क्रियते। भाष्ये प्रातिपदिकार्थः नाम कः इति न स्पष्टीकृतः। अतएव तत्र बहवः मतभेदाः आगताः। काशिकाकारेण अन्यदुक्तं, न्यासे अन्यदुक्तं, पदमञ्जर्याम् अन्यदुक्तं, भट्टोजीदीक्षितेन अन्यथा उक्तं वर्तते नियतोपस्थितिकः प्रातिपदिकार्थः इति। परन्तु
శేఖరకృత ప్రవృత్తి నిమిత్తం తదాశ్రయ ప్రాతిపదికార్థ ఇది స్వసిద్ధాంతం ప్రదర్శయామాస. ప్రవృత్తి నిమిత్త తదాశ్రయయో ప్రాతిపదికార్థత్వ స్వీకారేణ లింగగ్రహణం చరితార్థం ఇది స్వమతం సమర్థయతి శేఖరకారः. ఏతత్ సర్వం పాఠ్యాంశే వివ్రియతే. అత్ర ప్రవృత్తి నిమిత్తం తదాశ్రయः ఇత్యుక్తం తత్ ముఖ్యం భవతి. ముఖ్యస్య యథా గ్రహణం వర్తతే ఏవమేవ ఆరోపిత తదాశ్రయస్యాపి ప్రకృతే గ్రహణం వర్తతే. ఆరోపిత తదాశ్రయः కుత్ర సింహో మానవకः నహి మానవకः సింహः భవితుం అర్హతి. సింహత్వం తత్ర ఆరోప్యతే. ఏవంచ ఆరోపితః యః నామ సింహత్వవాన్ ఆరోపిత సింహత్వవాన్ యః మానవకः తతః అర్థాత్ తద్వాచకాత్ శబ్దాదపి ప్రథమా విభక్తి సిద్ధ్యతి. నామ ప్రవృత్తి నిమిత్త తదాశ్రయः ముఖ్యः ఏవమేవ ఆరోపితోపి గృహ్యతే ఇతి. తతః తత్రైవ శేఖరకృత మంజూషాకృత ఉక్తం వర్తతే. నామ శేఖరः ఏవం మంజూషా ఉభయమపి నాగేశకృతమేవ. మంజూషాకృత ఉచ్యతే తదనంతరం ఆరోపస్య నోపయోగः ఇతి. నామ సింహः మానవకः ప్రథమతః శక్యార్థమాదాయ సింహశబ్దస్య నిష్పత్తిర్భవతి. తతః మానవకశబ్దస్యాపి నిష్పత్తిర్భవతి. అనంతరం సింహः మానవకः इति अनयोः सम्बन्धः. पदस्य पदान्तरेण सम्बन्धः. तदानीमेव लक्षणायाः अवसरः. प्रातिपदिकवेलायां लक्षणायाः अवसरः नास्ति. एवञ्च आरोपस्य अत्र उपयोगः नास्ति इति ग्रन्थे प्रतिपाद्यते. यदि आरोपस्यापि ग्रहणं स्यात् तर्हि गंगायां घोषः तत्र गंगा तीरमुच्यते. ह्रस्वो नपुंसके प्रातिपदिकस्य प्रातिपदिक ह्रस्वत्वापत्तिः नपुंसक ह्रस्वत्वापत्तिः दोषः इति. अन्यः अंशः प्रातिपदिकार्धसूत्रस्य स्थाने तिङ् समानाधिकरणे प्रथमा इति वार्तिककृता न्यासः कृतः. यत्र तिङन्तेन सामानाधिकरण्यं वर्तते तत्र प्रथमा. तिङन्तेन सामानाधिकरण्यं नाम अयं पक्षः कदा संगच्छते? वाक्यसंस्कारपक्षे. तर्हि सिंहो मानवकः इत्यत्र कथं न हि मानवकः सिंहः भवति इत्युक्तौ तत्र मंजूषाकृता प्रतिपादितं वर्तते सामानाधिकरण्य योग्यता इति. सामानाधिकरण्यं नैव अपेक्ष्यते, सामानाधिकरण्य योग्यता. पूर्वं कदाचित् प्रतिपादितं वर्तते नानुबन्धकृतमनेकाल्त्वम् अनेकाल्शित् सर्वस्य. तत्र सर्वत्रापि अनुबन्धत्वयोग्यता. एवमेव अत्रापि अनुबन्धत्वयोग्यता. ततः भट्टोजी दीक्षितस्य मतं प्रतिपादितं वर्तते प्रत्ययः परश्च इति. नाम प्रत्ययः पर एव भवति इति किल नियमः. प्रत्ययः पर एव भवति. अनेन किं सिद्ध्यते? न केवला प्रकृतिः प्रयोक्तव्या नापि प्रत्ययः इति. केवलं राम इति प्रातिपदिकं प्रयोक्तुं योग्यं न भवति. एवं न केवल प्रत्ययः. प्रत्ययः परश्च इति नियमेन अयं नियमः सिद्धः. न केवला प्रकृतिः प्रयोक्तव्या नापि प्रत्ययः. तस्य फलितार्थकथनमेव अपदन्न प्रयुञ्जीत इति. अर्थात्
పరినిష్ఠితమేవ పదం ప్రయోక్తవ్యం ఇది. యావత్పర్యంతం ప్రక్రియాకార్యాణం యోగ్యతా వర్తతే తావత్పర్యంతం తత్ అపరినిష్ఠితమేవ భవతి. అపరినిష్ఠితం నైవ ప్రయోక్తవ్యం, పరినిష్ఠితమేవ ప్రయోక్తవ్యం. ఏవంచ పదం ప్రయోక్తవ్యం. కిం తత్పదం ఇత్యుక్తౌ సుబంతం తయంతం చ పదం పదసంజ్ఞం భవతి. అత్ర సుబంత విషయే విచారః క్రియతే. సుబంతం సుప్ యస్మాత్ సహ తత్, సుప్ యస్మాత్ తత్ సుబంతం ఇతి. స్వాది ప్రత్యయాః స్వౌజసమౌట్ ఇత్యాది సూత్రేణ విహితాః. తే ప్రత్యయాః కతి వర్తంతే? 21 ప్రత్యయాః. ఏతే ప్రత్యయాః కస్మాత్ విధీయంతే? జ్ఞా ప్రాతిపదికాత్ ఇది సూత్రమస్తి. జ్ఞంతాత్ ఆబంతాత్ ప్రాతిపదికాచ్చ ప్రత్యయాః విధీయంతే. అత్ర సంశయः భవతి. ప్రాతిపదికాత్ ప్రత్యయాः భవంతి ఇత్యుక్తం. కిం తత్ ప్రాతిపదికం ఇత్యుక్తౌ పారిభాషికం ప్రాతిపదికం ఉక్తం వర్తతే. కిం తత్? అర్థపదధాతురప్రత్యయః ప్రాతిపదికం కృత్తద్ధితసమాసాశ్చ ఇతి. తర్హి ప్రాతిపదికస్య అర్థः కः? కోయం ప్రాతిపదికార్థः? కः స్వాద్యర్థः इति संशयः प्रवर्तते. वैयाकरण सिद्धांत लघुमंजूषायां प्रातिपदिकार्थ निरूपणम् इति एकं प्रकरणं वर्तते. तस्मिन् प्रकरणे कोऽयं प्रातिपदिकार्थः, द्विकं प्रातिपदिकार्थः, त्रिकं प्रातिपदिकार्थः, चतुष्कं प्रातिपदिकार्थः, पंचकं प्रातिपदिकार्थः इति बहवः पक्षाः सन्ति. तेषु पक्षेषु पंचकं प्रातिपदिकार्थः स्वार्थ द्रव्य लिंग संख्या कारक पंचकं प्रातिपदिकार्थः अयं सिद्धांत पक्षः. तदनन्तरम् अर्थात् प्रातिपदिकार्थ निरूपणानन्तरं कस्मिन् अर्थे कः स्वादि प्रत्ययः प्रवर्तते एतदर्थं सुबर्ध विचारात्मकं प्रकरणम् आरब्धं वर्तते. तत्र सप्तविभक्तयः सन्ति. एताः विभक्तयः तत्तत् संज्ञासु प्रवर्तन्ते. कर्मणि द्वितीया, कर्तृकरणयोस्तृतीया, एवं रीत्या किल उक्तम्. अष्टाध्याय्यां प्रथमाध्याये चतुर्थपादे कारकसंज्ञाः उक्ताः. कारकसंज्ञाः कारके इति सूत्रात् आरब्धाः. तदनन्तरम् अपादानसंज्ञा एवं क्रमः वर्तते. ततः द्वितीयाध्याये तृतीयपादे विभक्तिविधायकानि सूत्राणि विवेचितानि. एतानि सूत्राणि एताः संज्ञाः अत्र सुबर्धविचारप्रकरणे मंजूषायां विविच्यन्ते. प्रातिपदिकार्थनिरूपणानन्तरं किमुक्तं? मंजूषायाम् आदिमं वाक्यं तत्प्रकृतिकसुबर्थः निरूप्यते. तत्प्रकृतिकसुबर्थः नाम पूर्वं किमुक्तं? प्रातिपदिकार्थः उक्तः. अतः प्रातिपदिकप्रकृतिकसुबर्थः. प्रातिपदिकात् स्वादयः प्रत्ययाः प्रवर्तन्ते. तेषाम् अर्थः कः इति एतेषां विचारः आवश्यकः. अत एव तदर्थम् इदं प्रकरणम् आरब्धम्. स्वौजसमौट् इत्यादि सूत्रेण 21 प्रत्ययाः उक्ताः. त्रयाणां प्रथमादि संज्ञाः प्रथमा द्वितीया तृतीया एवं रीत्या.
అష్టాధ్యాయ్యాం విభక్తిక్రమः అన్యథా వర్తతే. పంచమీం ఆరభ్య తత్ర విభక్తి విధాయకాని సూత్రాణి సంతి. పరంతు అత్ర పాఠక సౌకర్యాయ కిముక్తం విభక్తిక్రమः ఆశ్రీయతే. నామ ప్రథమతః ప్రథమ, ద్వితీయ, తృతీయ, చతుర్థి ఏవం రీత్యా విభక్తిక్రమం ఆశ్రిత్య అత్ర విచారः ప్రవర్తతే మంజూషాయాం. ప్రథమా విభక్తి విధాయకం సూత్రం ప్రాతిపదికార్థలింగ పరిమాణ వచన మాత్రే ప్రథమా ఇతి. ఏకం పదం. ప్రాతిపదికార్థశ్చ లింగంచ పరిమాణంచ వచనంచ. ప్రాతిపదికార్థలింగ పరిమాణ వచనాని తతః మాత్రశబ్దేన సమాసః కర్తవ్యః. మయూరవ్యంసకాదయశ్చ మయూరయంసకాదిత్వాత్ సమాసః కార్యః. సమాసః ద్విధా వర్తతే. నిత్యసమాసః, వైకల్పికసమాసః. యది నిత్యసమాసः తర్हि తత్ర విగ్రహవాక్యం అవిగ్రహः ప్రాయశः విగ్రహవాక్యం ప్రాయశः విగ్రహవాక్యం నైవ వర్తతే. అథవా అస్వపద విగ్రహः స్వపదేన విగ్రహవాక్యం నైవ వర్తతే. అతః నిత్యసమాసత్వాత్ అస్వపద విగ్రహः. ప్రాతిపదికార్థలింగ పరిమాణ వచనాన్యేవ అవధారణార్థక ఏవకారేణ ప్రాతిపదికార్థలింగ పరిమాణ వచన శబ్దస్య సమాసః. మయూరయంసకాదిత్వాత్ సమాసః. నామ ఏవ శబ్దేన అవధారణార్థక ఏవ శబ్దేన విగ్రహः, సమాసస్తావత్ మాత్రశబ్దేన. ఏవంచ ప్రాతిపదికార్థలింగ పరిమాణ వచన మాత్రం తస్మిన్ మాత్రశబ్దస్య ప్రాతిపదికార్థలింగ పరిమాణ వచన మాత్రే ఇది అస్తి కిల ద్వంద్వసమాసः. ద్వంద్వాంతే మాత్రశబ్దः శ్రూయతే. ద్వంద్వాంతే శ్రూయమానः ప్రత్యేకం సంబధ్యతే. ఏవంచ ప్రాతిపదికార్థమాత్రే, లింగమాత్రే, పరిమాణమాత్రే, వచనమాత్రే. ప్రాతిపదికార్థస్తావత్ సర్వత్ర వర్తతే. అత ఏవ కిముచ్యతే లింగమాత్రాద్యాధిక్యే. ప్రాతిపదికార్థేన సాకం లింగమాత్రం అధికతయా భాసతే, పరిమాణమాత్రం అధికతయా భాసతే. ఇది ఏవం రీత్యా తత్ర అర్థః ఉపవర్ణనీయः. భాష్యే ప్రాతిపదికగ్రహణం కిమర్థం ఇది విచారः కృతः. కోయం ప్రాతిపదికార్థः ఇది విచారः నాస్తి. ప్రాతిపదికార్థసూత్రం ఆరభ్య ప్రాతిపదికగ్రహణం కిమర్థం ఉచ్చైః నీచైః ఇది ఏవం రీత్యా విచారः ప్రవృత్తः. పరంతు ప్రాతిపదికార్థ శబ్దార్థः నైవ స్పష్టీకృతः. అత ఏవ వ్యాఖ్యాతారः విప్రతిపద్యంతే. అయం ప్రాతిపదికార్థः ఇది నిర్ణేతుం న శక్యతే. అత ఏవ ప్రాచీనమతం అన్యథా వర్తతే, నవ్యమతం అన్యథా వర్తతే. ఏతత్ సర్వం అత్ర వివ్రియతే. ప్రథమతః మంజూషాకారస్య ఆశయం, నాగేశభట్టస్య ఆశయం ప్రథమతః విచారయామः. నాగేశభట్టः మంజూషాయాం ప్రతిపాదయతి. ఆదావేవ స్వసిద్ధాంతం ప్రతిపాదయతి. ప్రాయశः పరకీయమతం ప్రదర్శ్య తన్నిరస్య తతః స్వకీయం మతం ప్రదర్శయతి. పరంతు అత్ర లఘుమంజూషాయాం ప్రాతిపదికార్థసూత్ర విచార సందర్భే ప్రథమతః స్వకీయం మతం ప్రదర్శయామాస. ప్రవృత్తి నిమిత్తం తదాశ్రయశ్చ ప్రాతిపదికార్థః ఇతి. ప్రవృత్తి నిమిత్తం తదాశ్రయః. ప్రవృత్తి నిమిత్తం తత్తచ్ఛబ్దాః ప్రయుజ్యంతే. తత్తచ్ఛబ్దానాం ప్రవృత్తౌ కించిత్ నిమిత్తం వర్తతే. తత్ ప్రవృత్తి నిమిత్తం. ప్రవృత్తి నిమిత్తం తదాశ్రయః ఉభయమపి ప్రాతిపదికార్థః. భాష్యే కిముక్తం?
ऋलिक्सूत्रभाष्ये चतुष्टयी शब्दानां प्रवृत्तिः इति किल। जातिशब्दाः जाति गुण क्रिया यदृच्छा चत्वारः शब्दाः। तदनन्तरं तत्रैव किमुक्तं न सन्ति यदृच्छा शब्दाः त्रयी शब्दानां प्रवृत्तिः नाम जातिवाचकाः गुणवाचकाः एवमेव क्रियावाचकाः। घटपट कृष्ण नील पाचकादयः एते जाति गुण क्रियावाचकाः शब्दाः। घटादयः जातिवाचकाः, कृष्णादयः गुणवाचकाः, पाचकादयः क्रियां प्रवृत्तिनिमित्तीकृत्य प्रवर्तन्ते एते शब्दाः पाकक्रियाम्। अतः पाचकादयः क्रियावाचकाः शब्दाः क्रियां प्रवृत्तिनिमित्तीकृत्य प्रवर्तमानाः शब्दाः। प्रातिपदिकं नाम पारिभाषिकम्। अर्धवदधातुरप्रत्ययः प्रातिपदिकम् इति। एवं कृत्तद्धितसमासाश्च। तत्र जातिः त्रयी शब्दानां प्रवृत्तिः इत्युक्तं किल। जातिः गुणः क्रिया एवं तदाश्रयः उभयं प्रातिपदिकार्थः प्रवृत्तिनिमित्तम् एवं तदाश्रयः उभयं प्रातिपदिकार्थः। किं तत् प्रवृत्तिनिमित्तत्वम् इति संशयः भवति। प्रवृत्तिनिमित्तत्वं नाम वाच्यत्वे सति वाच्यवृत्तित्वे सति वाच्योपस्थितीयप्रकारताश्रयत्वम् इति। वाच्यत्वे सति घटः घटपदेन घटत्वविशिष्टः घटः उच्यते। एवञ्च वाच्यत्वं घटत्वस्यापि वाच्यत्वं वर्तते। वाच्यत्वे सति वाच्यवृत्तित्वे सति घटः शक्यार्थः एवञ्च वाच्यः तद्वृत्ति घटत्वं घटवृत्ति घटत्वं। वाच्यत्वे सति वाच्यवृत्तित्वे सति तृतीयः अंशः वाच्योपस्थितीय प्रकारताश्रयत्वं। वाच्यार्थः कः? घटः। विशेष्यता घटनिष्ठा विशेष्यता। प्रकारः घटत्वं। प्रकारता कुत्र वर्तते? घटत्वे वर्तते। एवञ्च घटत्वनिष्ठ प्रकारता निरूपित घटनिष्ठ विशेष्यता। एवञ्च घटत्वे वाच्यत्वं वर्तते वाच्यवृत्तित्वं वर्तते वाच्योपस्थितीय प्रकारताश्रयत्वञ्च वर्तते। वाच्योपस्थितीय प्रकारता घटत्वनिष्ठा तदाश्रयत्वं घटत्वे वर्तते। एतदेव एवं गुणस्थले क्रियास्थलेपि एवमेव समन्वयः। पूर्वमुक्तं द्विकं प्रति प्रातिपदिकार्थः द्विकं प्रातिपदिकार्थः त्रिकं प्रातिपदिकार्थः पंचकं प्रातिपदिकार्थः एवं रीत्या सत्सु बहुषु पक्षेषु पंचकं प्रातिपदिकार्थः इति पक्षः सिद्धान्तितः वर्तते। प्रवृत्तिनिमित्तं तदाश्रयश्च प्रातिपदिकार्थः इति नागेशस्य सिद्धान्तः। प्राचीनैः भट्टोजीदीक्षितादिभिः नियतोपस्थितिकः प्रातिपदिकार्थः इत्युक्तं। तत्तु नोचितम् इति मनसि निधाय नागेशः सिद्धान्तीकरोति प्रवृत्तिनिमित्तं तदाश्रयश्च प्रातिपदिकार्थः इति। किम् अत्र प्रमाणं? नियतोपस्थितिकः अथवा सत्ता प्रातिपदिकार्थः बहूनि मतानि वर्तन्ते किल। भवता किमुच्यते? प्रवृत्तिनिमित्तं तदाश्रयः इति। अत्र प्रमाणं किम् इत्युक्तौ नागेशस्य अयं विशेषः वर्तते। यत्किमपि वस्तु प्रतिपादयति अवश्यं तत्र भाष्यकार तत्त्वं प्रतिपादयति, भाष्य वचनं प्रतिपादयति, प्रदर्शयति। अथवा
प्रमाणं प्रदर्शयति। विना प्रमाणम् अयम् इति न कुत्रापि वदति। अयं नागेशभट्टस्य विशेषः। अयं प्रतिपादयति लिंगादिग्रहणं चरितार्थम् इति। प्रवृत्तिनिमित्तं तदाश्रयः प्रातिपदिकार्थः नाम स्वार्थ द्रव्य उभयं प्रातिपदिकार्थः। एवं स्वीकारेण लिंगादिग्रहणं चरितार्थं। नो चेत् यदि पंचकं प्रातिपदिकार्थः तर्हि लिंगमपि प्रातिपदिकार्थः, वचनमपि प्रातिपदिकार्थः, परिमाणमपि प्रातिपदिकार्थः, तेषां वैयर्थ्यं स्यात्। अतः लिंगादिग्रहण चारितार्थ्यं संपादयितुं किं वक्तव्यं? प्रवृत्तिनिमित्तं तदाश्रयः प्रातिपदिकार्थः इति। तदेव उच्यते तेषामपि प्रातिपदिकार्थत्वात् इति। नागेशभट्टेन मंजूषायां तदेव उक्तं। किमुक्तं? तेषामपि प्रातिपदिकार्थत्वात्। केषां? लिंगादीनां। पंचकं प्रातिपदिकार्थः इत्येव ज्यायः। तदेव नागेशभट्टेन सिद्धान्तितं वर्तते। अर्थात् भाष्यकाराणाम् अत्रैव पक्षे निर्भरः वर्तते। अतएव पंचकं प्रातिपदिकार्थः इति। प्रकृते प्रवृत्तिनिमित्त तदाश्रययोः ग्रहणे किं प्रमाणं? लिंगादिग्रहणमेव प्रमाणम्। एवञ्च एतावता किं सिद्धं? कोऽयं प्रातिपदिकार्थः? प्रवृत्तिनिमित्तं तदाश्रयः। तर्हि प्रातिपदिकार्थः नाम प्रवृत्तिनिमित्त तदाश्रयः घटः, घटत्वविशिष्टः, मुख्यः। सिंहः माणवकः, सिंहत्ववान्, आरोपित सिंहत्ववान्। नायं मुख्यः। माणवके माणवकत्वं मुख्यं भवति, मुख्यः धर्मः भवति। न हि सिंहत्वं। कथं तत्र माणवकशब्दात् प्रथमा विभक्तिः लाक्षणिकस्थले इति प्रश्नः भवति। तस्य समाधानमुच्यते आरोपित तदाश्रयोऽपि ग्राह्यः। यथा मुख्यस्य ग्रहणम् एवमेव आरोपित तदाश्रयस्यापि ग्रहणम्। अतएव गौणलाक्षणिकस्थले सिंहो माणवकः अर्थात् अत्र माणवके सिंहत्वम् आरोप्यते। आरोपित सिंहत्ववत्वेन माणवकात् प्रथमा विभक्तिः सिद्ध्यति। नो चेत् गौणलाक्षणिकस्थले तत्र अग्निर्माणवकः। कथं माणवकशब्दात् द्वितीया सिद्ध्यति? यदि मुख्यस्यैव ग्रहणं स्यात् तर्हि गौणलाक्षणिकस्थले प्रथमा न सिद्ध्येत्। अतः यथा मुख्यस्य ग्रहणम् एवं आरोपितस्यापि प्रकृते ग्रहणम्। एवं रीत्या आरोपितस्यापि ग्रहणम् इत्युक्तं नागेशेन। परन्तु अयं सिद्धान्तयति आरोपस्य अत्र नोपयोगः। नागेशभट्टः लक्षणां नाङ्गीकरोति। अप्रसिद्ध शक्त्यैव लक्षणापि गतार्था भवति। एवं मंजूषायां निरूपितं वर्तते। अतः तन्मतानुरोधेन प्रतिपादयति आरोपस्य अत्र उपयोगः नास्ति। तर्हि सिंहो माणवकः, अग्निर्माणवकः इत्यादौ प्रथमायाः संपादनं कथम् इति तत्र प्रश्नः भवति। तस्य समाधानं तेनैव उच्यते। कथं? सिंहः माणवकः भवतु प्रथमतः सिंहशब्दस्य निष्पत्तिः, अनन्तरं माणवकशब्दस्य निष्पत्तिः। सिंहः शक्यार्थमादाय सिंहशब्दस्य
उत्पत्तिः क्रियते अर्थात् सिंहशब्दात् प्रथमा विभक्तिः क्रियते। एवं मानवकशब्दस्यापि निष्पत्तिः क्रियते। इदानीं सिंहशब्दः वर्तते, मानवकशब्दः वर्तते, तत्र प्रातिपदिकवेलायां लक्षणायाः अवकाशः नास्ति। ततः सिंहः मानवकः अनयोः सम्बन्धः भवतु अनन्तरं लक्षणा, तत्र अन्वयानुपपत्या तत्र लक्षणा भवतु, परन्तु पदनिष्पत्तिकाले लक्षणायाः अवकाशः नास्ति। अत एव गङ्गायां घोषः, तत्र लक्षणाश्रयणे गङ्गायां, तत्र यदि अत्रापि यदि स्वीक्रियेत तर्हि गङ्गायां घोषः गङ्गापदेन तीरम् उच्यते। तर्हि नपुंसकं भवति, तर्हि ह्रस्वो नपुंसके प्रातिपदिकस्य नपुंसकः ह्रस्वत्वापत्तिः। अतः आरोपः नैव आरोपावस्थायां न, किन्तु शक्यार्थमादायैव प्रथमा विभक्तिः कार्या। प्रासादे आस्ते शयने आस्ते इति। तत्र प्रासादे आस्ते सद्लुधातुः वर्तते, आस् धातुः वर्तते। अत्र सदिक्रिया आसिक्रियाद्वय साधनाधिकरण शक्तिद्वयं प्रासादे सदिक्रियासिक्रियाद्वय साधनाधिकरण शक्तिद्वयं वर्तते। तत्र सदिधातोः निष्पन्नेन घया अधिकरणम् अभिहितम्। अतः तत्र सप्तमी विभक्तिः नैव प्रवर्तते। घया अधिकरणस्य अभिहितत्वेन सप्तम्यधिकरणे च सप्तमी न प्रवर्तते, प्रथमा प्रवर्तते। तद्वारणाय वार्तिककृता किमुक्तं? तिङ् समानाधिकरणे प्रथमा, अर्थात् प्रातिपदिकार्धलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रमस्ति किल, तस्य स्थाने तिङ् समानाधिकरणे प्रथमा इति न्यासः कृतः। तत्र घटः, तर्हि तिङ् समानाधिकरण्यं नास्ति किल, अर्थात् तिङन्तेन समानाधिकरण्यं नास्ति। कथं प्रथमा विभक्तिः इत्युक्तौ तत्रैव उक्तम् अस्तिर्भवन्ति परः, तत्र अस्ति क्रिया वा भवति क्रिया वा तत्र अध्याह्रियते। घटः इत्युक्तौ घटोऽस्ति। एवं रीत्या तिङन्तेन समानाधिकरण्य सद्भावात् प्रथमा सिद्ध्यति इति तिङ् समानाधिकरणे प्रथमा इति वार्तिककारस्य कात्यायनस्य अयमेकः न्यासः। अत्र विषये विचारः प्रवर्तते। प्रातिपदिकार्थसूत्रं यदि स्यात् तर्हि पदनिष्पत्तिकाले लक्षणायाः अभावः कुतः? शक्यार्थमादाय, पूर्वमुक्तं मया, शक्यार्थमादाय पदानां निष्पत्तिः। सिंहो मानवकः इति नास्ति। इदानीं सिंह शक्यार्थमादाय सिंहशब्दस्य उत्पत्तिः सिंहः, मानवकः इति शब्दस्य उत्पत्तिः पदान्तरसम्बन्धे एव अन्वयानुपपत्या लक्षणा प्रवर्तते। एवञ्च पदनिष्पत्तिकाले लक्षणायाः अवसरः नास्ति, परन्तु तिङ् समानाधिकरणे प्रथमा। तिङन्तेन समानाधिकरण्यम् इत्युक्तौ यदि एकं पदं वर्तते, यदि घटः तावन्मात्रं वर्तते, तर्हि तिङन्तेन समानाधिकरण्यम् इति कथं वक्तुं शक्यते? अतः न्यूनातिन्यूनं पदद्वयम् अपेक्ष्यते। अर्थात् तिङ् समानाधिकरणे प्रथमा इति वाक्यसंस्कारपक्षे घटोऽस्ति, घट अस् लट्
एवं रीत्या वाक्यसंस्कारपक्षे तिङ्समानाधिकरणे प्रथमा इति वार्तिकस्य समन्वयः कर्तव्यः। तत्पक्षे अर्थात् तिङन्तेन सामानाधिकरण्यं वाक्यसंस्कारपक्षः तत्पक्षे प्रथमा प्रवृत्तिवेलायां लक्षणा दुर्वारा। कुतः? सिंह सु मानव सिंह मानवक अस् लट् एवं वक्तव्यं। केवल सिंह शब्दस्य निष्पत्तिः, केवल मानवक शब्दस्य निष्पत्तिः, तत्र विप्रतिपत्तिः नास्ति। यदा वाक्यसंस्कारपक्षः तदानीमेव लक्षणा अवश्यम् आश्रयणीया इति शंका जायते। अर्थात् लक्षणास्थले सिंहशब्दशक्यार्थे तिङ् सामानाधिकरण्यं नास्ति तर्हि प्रथमा न प्राप्नोति। सिंहः मानवकः। यथान्यासे दोषः नास्ति। यथान्यासः नाम प्रातिपदिकार्थलिङ्गपरिमाण, तदानीं दोषः नास्ति। यदा तिङ् समानाधिकरणे प्रथमा इति न्यासः क्रियते तर्हि सिंहः मानवक, इदानीं तिङन्तेन समानाधिकरण्याभावात् प्रथमा न सिद्ध्यति किल इति शंका कृता। तस्य समाधानमुच्यते तिङन्तार्थेन अन्वययोग्यम् इति। नाम तिङन्तार्थेन इदानीम् अन्वयः अस्ति वा न वा इति विचारस्य अवसरः नास्ति। तिङन्तार्थेन अस्य अन्वययोग्यता अस्ति वा न वा। तिङ् सामानाधिकरण्यम् अर्थात् तिङन्तार्थेन अन्वययोग्यता इति। सिंहः अस्ति। तिङन्तार्थेन अन्वययोग्यता अस्ति वा न वा? अस्ति। मानवकः अन्वययोग्यता अस्ति, अतएव प्रथमा सिद्ध्यति। न तु तदन्वयबोधोत्तरं प्रथमोत्पत्तिः अनेन वार्तिकेन बोध्यते। नाम तदन्वयबोधोत्तरं सिंह मानवक पदार्थयोः अन्वयबोधोत्तरं प्रथमोत्पत्तिः इति न अनेन वार्तिकेन बोध्यते। नाम तिङन्तार्थेन अन्वयबोधोत्तरं प्रथमा इति तु नार्थः। तिङन्तार्थेन अन्वययोग्यता यदि अस्ति चेत् तदानीं तत्र प्रथमा सिद्ध्यति। एवमेव अवश्यं वक्तव्यम्। तिङन्तार्थेन अन्वयबोधोत्तरं प्रथमा इति वक्तुं न शक्यते। नो चेत् न केवलं गौणलाक्षणिकस्थले दोषः, किन्तु मुख्यस्थलेपि दोषः। चैत्रः पचति, इदानीं चैत्र पच् लट् वाक्यसंस्कारपक्षः। तत्र भवता किमुक्तं? तिङन्तेन सामानाधिकरण्ये प्रथमा कर्तव्या। तर्हि कथम् इत्युक्तौ अत्रापि चैत्र इत्यस्मात् अस्ति सामानाधिकरण्येन प्रथमा कार्या। ततः पचतिना योगः, न तु पचतिना योगे चैत्र इत्यस्मात् प्रथमा इति तु न। अर्थात् चैत्रकर्तृकः पाकः, चैत्रकर्तृकः चैत्राभिन्नः यः कर्ता तन्निष्ठः विक्लिच्यनुकूलः व्यापारः। नाम नैयायिकमतानुसारेण प्रथमान्तार्थमुख्यविशेष्यकः बोधः। अस्माकं वैयाकरणानां मतानुसारेण व्यापारधात्वर्थ मुख्यविशेष्यकः बोधः। एवञ्च प्रकृते
अस्ति समानाधिकरण्येन प्रथमतः चैत्रशब्दात् प्रथमा विभक्तिः न तु तिङन्तार्थान्वयोत्तरम् इति मनसि स्थापनीयम्। तत्र योग्यता निवेशिता, योग्यतानिवेशे किं प्रमाणं? तिङ् समानाधिकरणे एतावन्मात्रमस्ति। प्रातिपदिकार्थ इति सूत्रस्य स्थाने तिङ् समानाधिकरणे प्रथमा इति न्यासः कृतः। परन्तु तत्र किमुक्तं? तिङन्तेन अन्वययोग्यता, तिङन्तार्थेन इदानीम् अन्वयः इति नोच्यते। तिङन्तार्थेन अन्वययोग्यता अस्ति वा न वा इति। अत्र किं प्रमाणं? योग्यतानिवेशे किं प्रमाणम् इत्युक्तौ प्रमाणं प्रदर्श्यते शत्रुशानचोश्च निमित्तभावात् तिङः अभावः तयोरपवादत्वात् इति। अनन्तरं वर्तते तिङ् समानाधिकरणे प्रथमा इति। तदनन्तरं शत्रुशानचोश्च निमित्तभावात् तिङः अभावः तयोरपवादत्वात् इति वार्तिककृतः स्वयम् उक्तं। नाम तिङ् समानाधिकरणे प्रथमा इति स्वकीयन्यासे दोषं प्रदर्शितवान्। कथं? देवदत्तः पचति। देवदत्त वाक्यसंस्कारपक्षः किल? देवदत्त पच ल। अत्र तिङ् समानाधिकरणे प्रथमा इति प्रथमा विभक्तिः कर्तव्या। यावत्पर्यन्तं तिङः उत्पत्तिः न भवति तावत्पर्यन्तं प्रथमा नोत्पद्यते। देवदत्त पच ल, तिङः उत्पत्तिः नास्ति, तर्हि प्रथमायाः उत्पत्तिः तावत्पर्यन्तं न भवति। तर्हि सर्वेषां विभक्तिप्रत्ययानाम् उपस्थितिर्भवति। नाम तिङ् समानाधिकरणे प्रथमा इति नास्ति नियमः। तिङ् नास्ति। यदि तिङ् नास्ति प्रथमा इति नियमः नास्ति। यदि नियमः नास्ति तर्हि समूहालम्बनं, सर्वेषां विभक्तिप्रत्ययानाम् उपस्थितिः। लटः शत्रुशानचौ अप्रथमा समानाधिकरणे इति किल सूत्रं। शत्रुशानच् विधायकं, तत्र अप्रथमा इति पर्युदासः। तस्य को वार्थः? प्रथमान्तभिन्न द्वितीयान्तादि समानाधिकरण्ये शत्रुशानचौ प्राप्नुतः। प्रथमान्तभिन्न द्वितीयान्तादि समानाधिकरण्ये। इदानीं प्रथमान्तभिन्न द्वितीयान्तादि समानाधिकरण्यमस्ति, अतः निमित्तभावात् निमित्तमस्ति शत्रुप्रत्ययः शानच् प्रत्ययः, न तु तिङः। एवञ्च तिङ् अभावेन देवदत्तः पचति प्रथमा न स्यात्। एतदर्थं योग्यता निवेशनीया। तदनन्तरं भाष्यकृता किमुक्तम्? एवं दोषः दत्तः। अनन्तरं तत्र भाष्ये किमुक्तं? पाक्षिकः एष दोषः इति। नाम तिङ् समानाधिकरणे प्रथमा इति न्यासे योऽयं वार्तिककृता दोषः प्रदर्शितः। कोऽयं दोषः प्रदर्शितः? देवदत्तः पचति इत्यत्र देवदत्तशब्दात् तिङ् समानाधिकरण्याभावेन प्रथमा न स्यात् इति दोषः प्रदर्शितः। अयं पाक्षिकः
इति भाष्यकाराः तत्र भाष्यकारैः उच्यते समाधीयते। तस्य को वा अभिप्रायः? तिङन्तेन सामानाधिकरण्य योग्यता वर्तते, सामानाधिकरण्य योग्यतायाः सत्वेन देवदत्त शब्दात् प्रथमा सिद्ध्यति। अतः अयं दोषः पाक्षिकः इति। अर्थात् पाक्षिकः एष दोषः इति भाष्यवचनात् तिङन्तेन सामानाधिकरण्य योग्यता ध्वन्यते। वाक्य संस्कार पक्षे योग्यता निवेशः आवश्यकः। न केवलम् अत्रैव सर्वत्र योग्यता निवेशः अपेक्षते। कारकाधिकारस्थानि कतिचन सूत्राणि परिशीलयामः। कारकाधिकारस्थ सूत्रविषये एषा रीतिः अवश्यम् आश्रयणीया। कर्तुरीप्सिततमं कर्म, कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं भवति। अर्थात् प्रकृतधात्वर्थ व्यापारजन्य फलाश्रयत्वं कर्मत्वम् इति किल उच्यते। तण्डुलं पचति, कारकं सत् कर्मसंज्ञकं भवति इति किल। कारके इत्यधिक्रियते, कारकं सत् कर्म अर्थात् क्रियाजनकत्वरूप कारकत्वं, कारकत्वं व्यापकधर्मः, कर्मत्वं व्याप्यधर्मः। क्रियाजनकत्वरूप कारकत्वं तद्व्याप्य कर्मत्वञ्च अनेन सूत्रेण उभयं विधीयते। वाक्य संस्कार पक्षे इयं रीतिः उपपादनीया। तत्रैव उपपद्यते। केवलं तण्डुलम् इत्युक्तौ तत्र तण्डुलाभिन्नं कर्म इति बोधः जायते, परन्तु तण्डुलाभिन्नं कर्म इत्युक्तं, कर्म इत्युक्तौ धात्वर्थ व्यापारजन्य फलाश्रयत्वम् अर्थात् कर्मत्वादि संपादक क्रिया कुत्र अस्ति? नास्ति, तण्डुलम् इत्युक्तम्। अतः कर्मत्वादि संपादक योग्य क्रिया मनसि वर्तते। तण्डुलम् इत्युक्तौ तण्डुलं पचति। अतः कर्मत्वादि संपादक योग्य क्रियां स्वीकृत्य कर्मत्वादिकम् उपपादनीयम्। एवं रीत्या कारकाधिकारस्थ सूत्र विषये इयं रीतिः नाम योग्यतां विनिवेश्य उपपादनम् अवश्यं कर्तव्यम्। अन्यत्रापि इयं रीतिः दृश्यते, न केवलम् अत्रैव। युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः युष्मद्युपपदे इत्युच्यते। युष्मच्छब्देन सामानाधिकरण्यम् इति। त्वं गच्छसि भवतु, गच्छसि तत्र युष्मच्छब्द सामानाधिकरण्यं कुत्र अस्ति? तदर्थं योग्यता तत्र आश्रयणीया। नाम युष्मच्छब्देन सामानाधिकरण्य योग्यता इति। एवं अर्धवत् सूत्रे भाष्ये शुक्लमित्युक्ते कर्म निर्दिष्टं कर्ता च क्रिया च अनिर्दिष्टौ, अभ्याज इत्युक्ते क्रिया निर्दिष्टा कर्ता कर्म च अनिर्दिष्टे, देवदत्त इत्युक्ते कर्ता निर्दिष्टः यतरत् अनिर्दिष्टम्। इह इदानीं गामभ्याज शुक्लां देवदत्ता इत्युक्ते सर्वं निर्दिष्टम् इत्युक्तम्। किमुक्तं तत्र? देवदत्त इत्युक्ते कर्ता निर्दिष्टः, परन्तु व्यापाराश्रयः कर्ता, धातुः कुत्र अस्ति? गाम् इत्युक्ते कर्म निर्दिष्टम् इत्युच्यते। प्रकृतधात्वर्थ व्यापारजन्य फलाश्रयत्वं कर्मत्वं। तत्र सर्वत्रापि तत्तत् कारकादि मात्र प्रयोगः यत्र वर्तते, गाम् अथवा शुक्लाम् अथवा चैत्र, एवं रीत्या यत्र यत्र
तत्तत् कारकादि मात्र प्रयोगः वर्तते तत्र सर्वत्रापि योग्य सर्वक्रियाध्याहारे प्रसक्ते तत्र तण्डुलं पचति एकम् उदाहरणं पश्यामः। तण्डुलं पचति इत्यत्र विप्रतिपत्तिः नास्ति। तण्डुलम् इत्युक्तौ योग्यक्रिया, योग्यक्रिया इत्युक्तौ पचति योग्यक्रिया, तण्डुलम् आनयति तत् सापि योग्यक्रिया। योग्यक्रियाः बह्व्यः वर्तन्ते। एवं बहु क्रियाणाम् अध्याहारे प्रसक्ते अयं क्रियाप्रयोगः नियमार्थः। अयं तण्डुलं पचति अयमेव तत्र प्रयोक्तव्यः इति। प्रवृत्तिनिमित्तं तदाश्रयश्च प्रातिपदिकार्थः इति। शेखरकारः इत्युक्तौ मञ्जूषाकारः सर्वत्र प्रवृत्तिनिमित्तं तदाश्रयः। यमर्थं प्रातिपदिकं न व्यभिचरति सः प्रातिपदिकार्थः। स्त्रीत्वादिना च विना स्त्रियादिशब्दानां प्रयोगाभावः इति प्रदीपे कैयटः। अन्वयव्यतिरेकाभ्यां यस्य प्रातिपदिकस्य यः अर्थः अपधारितः प्रवृत्तिनिमित्त तदाश्रयरूपः तदधिकव्यावृत्त्यर्थं मात्रग्रहणम् इति भावः इति उद्योते नागेशभट्टः। नियतोपस्थितिकः प्रातिपदिकार्थः। यस्मिन् प्रातिपदिके उच्चारिते यस्यार्थस्य नियमेन उपस्थितिः सः प्रातिपदिकार्थः इति भट्टोजी दीक्षितः। तत्र अलिङ्गाः नियतलिङ्गाश्च प्रातिपदिकार्थमात्रस्य उदाहरणं भट्टोजी दीक्षितमतानुसारेण। प्रातिपदिकार्थे इति सूत्रस्य स्थाने अर्धे लिङ्गे च प्रथमा इति न्यासं करोति भट्टोजी दीक्षितः। अर्धे कस्यार्धे इति आकांक्षा जायते। यस्मात् स्वादिविधिः तस्य। कस्मात् स्वादिविधिः ज्ञाप्रातिपदिकात् इति सूत्रं वर्तते। अतः प्रातिपदिकात् स्वादयः विधीयन्ते। लिङ्गस्यापि नियमेन प्रातिपदिकजन्य नियतोपस्थितिकत्वं वर्तते। कृष्णः पुंस्त्वं रमा स्त्रीत्वम् एवञ्च लिङ्गस्यापि नियमेन प्रातिपदिकजन्य नियतोपस्थितिकत्वात् तत्र प्रातिपदिकार्थे प्रथमा। एवं हिमानि मृडानि महद्धिमं तत्र पुंयोगमहत्वादेः नियमतः भानं वर्तते, नियतोपस्थितिकत्वं वर्तते, तत्रापि प्रथमा सिद्ध्यति। एवं परिमाणमपि नियतोपस्थितिकम्। एवं भट्टोजी दीक्षितस्य मतं। परिमाणमपि नियतोपस्थितिकं तत्रापि प्रथमा सिद्ध्यति। एवञ्च अर्धे प्रथमा। अनेन सर्वस्यापि गतार्थता। तर्हि लिङ्गे प्रथमा। किमर्थं? तटः तटी तटम् इति लिङ्गोदाहरणं। यथा न्यासे अर्थात् प्रातिपदिकार्धलिङ्गपरिमाण इति न्यासः तर्हि हिमानि इत्यादौ अधिकं भासते, तत्र प्रथमा न सिद्ध्येत् इति भट्टोजी दीक्षितः अभिप्रैति।